प्रसीद मम भास्करा दिवाकरा नमोस्तुभ्यं प्रभाकरा नमोस्तुते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपत्मजं श्वेतापद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। श्वेतापद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जवायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धुकापुष्पसङ्काशं हारकुण्डलभूषितम् एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम्। एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगदत्कर्तारं महत्यजप्रदेपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतं नाथं जिनानाविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। इति श्री शिवप्रोक्तं सूर्याश्रितकं सम्पूर्णम्। सूर्याश्रितकं पाते नित्यं ग्रहपीडा प्रणानाशनम्। अपुत्रो लभते पुत्रं दारिद्रो धनवान् भवेत्। अमिषं मधुपानं च यः करोति रवर्दिने सप्तजन्मा भाविद रोगी जन्म जन्मादरता। स्त्रीतैला मधुमांसानि एते यजन्ति रवर्दिने। न व्याधि शोका दारिद्र्यं सूर्यालोकं च गच्छति। आदिदेव नमस्तुभ्यं प्रसीद मम भास्करा दिवाकरा नमोस्तुभ्यं प्रभाकरा नमोस्तुते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपत्मजं श्वेतापद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। श्वेतापद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जवायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धुकापुष्पसङ्काशं
शङ्काशं हारकुण्डलभूषितम् एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम् एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगदत्कर्तारं महत्यजप्रदेपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतं नाथं जिनानाविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् इति श्री शिवप्रोक्तं सूर्याश्रितकं सम्पूर्णम् सूर्याश्रितकं पाते नित्यं ग्रहपीडा प्रणानाशनम् अपुत्रो लभते पुत्रं दारिद्रो धनवान् भवेत् अमिषं मधुपानं च यः करोति रवर्दिने सप्तजन्मा भाविद रोगी जन्म जन्मादरता स्त्रीतैला मधुमांसानि एते यजन्ति रवर्दिने न व्याधि शोकादारिद्र्यं सूर्यालोकं च गच्छति आदिदेव नमस्तुभ्यं प्रसीद मम भास्करा दिवाकरा नमोस्तुभ्यं प्रभाकरा नमोस्तुते सप्ताश्वरथमारूढं प्रचण्डं कश्यपत्मजं श्वेतापद्माधरं देवं तं सूर्यं प्रणमाम्यहम् श्वेतापद्माधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् बृंहितं तेजसां पुञ्जवायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धूकापुष्पसङ्काशं हारकुण्डलभूषितम् एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम् एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगदत्कर्तारं महत्यजप्रदेपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतं नाथं जिनानाविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् इति श्री शिवप्रोक्तं सूर्याश्रितकं सम्पूर्णम् सूर्याश्रितकं पाते नित्यं ग्रहपीडा प्रणानाशनम् अपुत्रो लभते पुत्रं दारिद्रो धनवान् भवेत् अमिषं मधुपानं च यः करोति रवर्दिने सप्तजन्मा भाविद रोगी जन्म जन्मादरता स्त्रीतैला मधुमांसानि एते यजन्ति रवर्दिने न व्याधि शोकादारिद्र्यं सूर्यालोकं च गच्छति
प्रभाकरा नमोस्तुते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपत्मजं श्वेतापद्माधरं देवं तं सूर्यं प्रणमाम्यहम्। श्वेतापद्माधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जवायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकापुष्पसङ्काशं हारकुण्डलभूषितम् एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम्। एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगदत्कर्तारं महत्यजप्रदेपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतं नाथं जिनानाविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। इति श्री शिवप्रोक्तं सूर्याश्रितकं सम्पूर्णम्। सूर्याश्रितकं पाते नित्यं ग्रहपीडा प्रणानाशनम्। अपुत्रो लभते पुत्रं दारिद्रो धनवान् भवेत्। अमिषं मधुपानं च यः करोति रवर्दिने सप्तजन्मा भाविद रोगी जन्म जन्मादरता। स्त्रीतैला मधुमांसानि एते यजन्ति रवर्दिने। न व्याधि शोका दारिद्र्यं सूर्यालोकं च गच्छकना। आदिदेव नमस्तुभ्यं। प्रसीद मम भास्करा। दिवाकरा नमोस्तुभ्यं। प्रभाकरा नमोस्तुते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपत्मजं श्वेतापद्माधरं देवं तं सूर्यं प्रणमाम्यहम्। श्वेतापद्माधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जवायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकापुष्पसङ्काशं हारकुण्डलभूषितम् एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम्। एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम्। तं
सूर्यं जगदत्कर्तारं महत्यजप्रदेपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं तं सूर्यं जगतं नाथं जिनाना विज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् इति श्री शिवप्रोक्तं सूर्याश्रितकं सम्पूर्णम् सूर्याश्रितकं पाते नित्यं ग्रहपीडा प्रणानाशनम् अपुत्रो लभते पुत्रं दारिद्रो धनवान् भवेत् अमिषं मधुपानं च यः करोति रवर्दिने सप्तजन्मा भाविद रोगी जन्म जन्मादरता स्त्रीतैला मधुमांसानि एते यजन्ति रवर्दिने न व्याधि शोका दारिद्र्यं सूर्यालोकं च गच्छकना आदिदेव नमस्तुभ्यं प्रसीद मम भास्करा दिवाकरा नमोस्तुभ्यं प्रभाकरा नमोस्तुते सप्ताश्वरथमारूढं प्रचण्डं कश्यपद्मजं श्वेतापद्माधरं देवं तं सूर्यं प्रणमाम्यहं श्वेतापद्माधरं देवं तं सूर्यं प्रणमाम्यहम् लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् बृंहितं तेजसां पुञ्जवायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम् बन्धुकापुष्पसङ्काशं हारकुण्डलभूषितम् एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम् एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगदत्कर्तारं महत्यजप्रदेपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् तं सूर्यं जगतं नाथं जिनाना विज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम् महापापहरं देवं तं सूर्यं प्रणमाम्यहम् इति श्री शिवप्रोक्तं सूर्याश्रितकं सम्पूर्णम् सूर्याश्रितकं पाते नित्यं ग्रहपीडा प्रणानाशनम् अपुत्रो लभते पुत्रं दारिद्रो धनवान् भवेत् अमिषं मधुपानं च यः करोति रवर्दिने सप्तजन्मा भाविद रोगी जन्म जन्मादरता स्त्रीतैला मधुमांसानि एते यजन्ति रवर्दिने न व्याधि शोका दारिद्र्यं सूर्यालोकं च गच्छकना आदिदेव नमस्तुभ्यं प्रसीद
प्रभाकरा नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपत्मजं श्वेतापद्माधरं देवं तं सूर्यं प्रणमाम्यहम्। श्वेतापद्माधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महाशूरं ब्रह्मा विष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुञ्जवायुम् आकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकापुष्पसङ्काशं हारकुण्डलभूषितम् एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम्। एकाचक्राधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगदत्कर्तारं महत्यजप्रदेपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतं नाथं जिनानाविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। इति श्री शिवप्रोक्तं सूर्याश्रितकं सम्पूर्णम्। सूर्याश्रितकं पाते नित्यं ग्रहपीडा प्रणानाशनम्। अपुत्रो लभते पुत्रं दारिद्रो धनवान् भवेत्। अमिषं मधुपानं च यः करोति रवर्दिने सप्तजन्मा भाविद रोगी जन्म जन्मादरता। स्त्रीतैला मधुमांसानि एते यजन्ति रवर्दिने। न व्याधि शोका दारिद्र्यं सूर्यालोकं च गच्छति।